आत्मविद्या महाविद्या श्रीविद्या कामधेनुकाय स्वाहा। श्री षोडशाक्षरी विद्या त्रिकोटा कामकोटिकाय स्वाहा। कटाक्षगङ्गदेवता कमलाकोटिदेवताय स्वाहा। स्थिरस्थिता चन्द्रिभा बालचन्द्रस्वाय स्वाहा। समयस्तारय प्रख्या त्रिकोणां प्रदीपिकाय स्वाहा। दाक्षायणी दैत्यान्ते दक्ष यज्ञविलासिनी स्वाहा। सरासोर्जयगायत्री स्वाहा। गुरुमूर्तिर्गुणनिर्गोमाता भोजन्मुखो स्वाहा। देवी सीन्द्रनेतस्था दरः काकरूपिणी स्वाहा। भगवन्मुखराकान्त त्रिमण्डल पूजिता स्वाहा। कलात्मिका कलानाथ काव्यावलोकनोदन्ती स्वाहा। कथामर्मावाणी सत्यरक्षणदेवता स्वाहा। आदिशक्तिवे आत्मप्रभा पावनाकृति स्वाहा। अनेक कोटि ब्रह्मांड जननी देवी केवलागुख्य कैवल्यप्रदानी स्वाहा। त्रिपुरात्रि जगद्वन्द्या त्रिमूर्ति तुलसेस्पति स्वाहा। प्रेक्षदीपगन्धाढ्या सिन्धुतुलकान्तिका स्वाहा। उमा शैलेन्द्रतनया गौरी गन्धर्वदेवता स्वाहा। विश्वगर्भा स्वर्णगर्भा वरदा।